श्री <Sedident"> स्वामी समर्थ जय जय स्वामी समर्थ माता आ लक्ष्मीसा मंत्र अवश्य पठन श्रवण करा ओम श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मीये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मीये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मये नमः ॐ श्रीं ह्रीं क्लीं श्रीं श्रीं सिद्धलक्ष्मये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मीये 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 नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मीये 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 नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मीये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मीये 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 नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मीये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मये नमः ॐ श्रीं ह्रीं क्लीं श्रीं सिद्धलक्ष्मीये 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 नमः ॐ श्रीं ह्रीं क्लिम श्रीं सिद्ध लक्ष्मीये नमः